My name is Sitanya. I'm from Chennai. I'm going to recite the Ganesha Pancharatnam Stotram. उदागरक्तमोदकं सदा विमुक्ति साधकं कलाधरावदंशकं विलासिरोगरक्षकं मुदागरक्तमोदकं सदा विमुक्ति साधकं कलाधरावदंशकं विलासिरोगरक्षकम् अनायकैकनायकं विलासिदेवदैत्यकं नतासुभासुनाशकं नमामि तं विनायकम्, नमामि तं विनायकम्। तदेतरातिभीकरं न भूतिताकभास्वरम् अमत्सुरारिनिर्जरं न तातिकापदुक्षरं सुरेश्वरं निधीश्वरं गणेश्वरं गणेश्वरं महेश्वरं तमाजये परात्परं निरन्तरम्, परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यगुञ्जनं नरेदरोदरम्बरं परेवमत्रलक्षणं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करो नमस्कृता नमस्करो निभास्वरम्। अकिञ्चनातिमार्जनं चिरन्तनो त्रिपातरं पुरारिपुन्दरं सुरारिगर्भसर्वणं प्रबन्ध शपीशनं तरञ्जया विभूषणं कपोलतारवारणं भजे पुरा मारणं, भजे पुराणमारणम्। वेदान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्तरूपमन्तहीनरं रायरन्तरम् अनन्तरे निरन्तरं वसन्तमेव योहिनं तमेकदन्तवेमतं विचिन्तयामि सन्ततम्, विचिन्तयामि।